नमो भगवते वासुदेवाय। श्रीशुक उवाच इन्द्रस्तदात्मनः पूजां विज्ञाय विहतान् नृप गोपेभ्यः कृष्णनाथेभ्यो नन्दादिभ्यश्चुकोपसः गणं सांवर्तकन्नाम मेघानां चान्तकारिणाम् इन्द्रः प्राचोदयत्क्रुद्धो वाक्यं चाहेशमान्युता अहो श्रीमदमाहात्म्यं गोपानां काननौकसा कृष्णं मर्त्यमुपाश्रित्य ये चक्रुर्देवहेलनम् यथा दृढैः कर्ममयैः क्रतुभिर्नामनोनिभैः विद्यामान्वीक्षिकीं हित्वा तितीर्षन्ति भवार्णवम् वाचालं बालिशं स्तब्धमज्ञं पण्डितमानिनं कृष्णं मर्त्यमुपाश्रित्य गोपामे चक्रुरप्रियम् येषां श्रियावलिप्तानां कृष्णेनाध्मायितात्मनां धुनुतः श्रीमदस्तम्भं पशोन्नयत संक्षयम् अहं चैरावतन्नागमारुह्यानुव्रजे व्रजम् मरुद्गणैर्महावीर्यैर्नन्दगोष्ठजिघांसया श्रीशुक उवाच इत्थं मघवता ज्ञप्ता मेघा निर्मुक्तबन्धनाः नन्दगोकुलमासारैः पीडयामासुरोजसा विद्योतमाना विद्युद्भिस्तनन्तस्तनयित्नुभिः तीव्रैर्मरुद्गणैर्नुन्ना बवृषुर्जलशर्कराः स्थूणा स्थूला वर्षधारा मुञ्चन् स्वभ्रेष्वभीक्ष्णशः जलौघैः प्लाव्यमाना भूर्नादृश्यत नतोन्नतम् अत्यासारातिवातेन पशवो जातवेपनाः गोपा गोप्यश्च शीतार्ता गोविन्दं शरणं ययुः शिरः सुतांश्च कायेन प्रच्छाद्यासारपीडिताः वेपमाना भगवतः पादमूलमुपाययुः कृष्ण कृष्ण महाभागत्वन्नाथं गोकुलं प्रभो त्रातुमर्हसि देवान्नः कुपिताद्भक्तवत्सल शिलावर्षनिपातेन हन्यमानमचेतनं निरीक्ष्य भगवान् मेने कुपितेन्द्रकृतं हरिः अपर्त्वत्युल्बणं वर्षमतिवातं शिलामयं स्वयागे विहते स्माभिरिन्द्रो नाशाय वर्षति तत्र प्रतिविधिं सम्यगात्मयोगेन साधये लोकेशमानिनां मौढ्याद्धरिष्ये श्रीमदन्तमः न हि सद्भावयुक्तानां सुराणामीश विस्मयः मत्तो सदां मानभङ्गः प्रशमायोपकल्पते तस्मान्मच्छरणं गोष्ठं मन्नाथं मत्परिग्रहम् गोपाये स्वात्मयोगेन सोऽयं मे व्रत आहितः इत्युक्त्वैकेन हस्तेन कृत्वा गोवर्धनाचलं दधारलीलया कृष्णश्छत्राकमिव बालकः अथाह भगवान् गोपान् हेम्बतातव्रजौकसः यथोपजोषं विशत गिरिगर्तं सगोधनाः न त्रास इह वः कार्यो मध्यस्ताद्रिनिपातने वातवर्षभजेनालन्दत्राणं विहितं हि वः तथा निर्विविशुर्गर्तं कृष्णाश्वासितमानसाः यथावकाशं सधनाः सव्रजाः सोपजीविनः क्षुत्रुड्व्यथां सुखापेक्षां हित्वा तैर्व्रजवासिभिः वीक्ष्यमाणो दधावद्रिं सप्ताहन्नाचलत्पदात् कृष्णयोगानुभावन्तन्दिशाम्येन्द्रोऽतिविस्मितः निस्तम्भो भ्रष्टसङ्कल्पस्वान्मेघान् सन्न्यवारयत् खं व्यभ्रमुदितादित्यं वातवर्षं च दारुणम् निशाम्योपरतं गोपान् गोवर्धनधरोऽब्रवीत् निर्यातत्यज तत्रासं गोपाः सस्त्रीधनार्भकाः उपारतं वातवर्षं युधप्रायाश्च निम्नगाः ततस्ते निर्ययुर्गोपाः स्वं स्वमादाय गोधनम् शकटोढोपकरणं स्त्रीबालस्थविराः शनैः
भगवानपि तं शैलं स्वस्थाने पूर्ववत् प्रभुः पश्यतां सर्वभूतानां स्थापयामास लीलया तं प्रेमवेगान्निभृता व्रजौकसो यथा समीयुः परिरम्भणादिभिः कोऽप्यश्च सस्नेहमपोजयन्मुदा दध्यक्षताद्भिर्युयुजुः सदाशिषः यशोदारोहिणी नन्दो रामश्च बलिनाम्बरः कृष्णमालिङ्ग्य युयुजुराशिषस्नेहकातराः दिवि देवगणाः साध्याः सिद्धगन्धर्वचारणाः तुष्टुवुर्मुमुचुस्तुष्टाः पुष्पवर्षाणि पार्थिवा शङ्खदुन्दुभयोने दुर्दिवि देवप्रणोदिताः जगुर्गन्धर्वपतयस्तुम्बुरुप्रमुखा नृपा ततोऽनुरक्तैः पशुपैः परिश्रितो राजन्सगोष्ठं सबलो व्रजद्धरिः तथा विधान्यस्य कृतानि गोपिका गायन्त्य ईयुर्मुदिता हृदि स्पृशः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे पञ्चविंशोऽध्यायः सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।